करालवदनां घोरां मुक्तकेशीं मृभुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यश्चिन्नशिरःखड्गवामाधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्ध्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालीगलदुर्धिरचर्चितां कर्णावतंसदानीतशवयुगमभयानकां घोरदंष्ट्रां करालास्यां पीनोन्नतपयोधराम् महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालीगलदुर्धिरचर्चितां कर्णावतंसदानीतशवयुगमभयानकां घोरदंष्ट्रां करालास्यां पीनोन्नतपयोधराम् सवाराङ्करसङ्घातैस्तकान्तीं हसन्मुखीं तृक्कद्वयगलदरक्तधारा विस्फुरिताननां घोरनावाङ्महारौद्रीं श्मशानालयवासिनीं बालार्कमण्डलाकारलोचनस्थितयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोच्चयां भवरूपमहादेवहृदयोपरि संस्थितां शिवाभिर्घोररावाभिः चतुर्दिक्षु समन्वितान् महाकालेन च समं विपरीतरतातुरान्